पङ्क्यासः बृहत्तु शृणीहाकमुत्सूचिभिः शम्यन्तु तव द्विपदायाश्च तुपपदास्त्रिपदायाश्च कटपदाः विच्छन्दायाश्च सच्छन्दाः सूचिभिः शम्यन्तु तव सहस्रोमाः सहच्छन्दस आवृताः सह परमारिकायाः सप्तदेव्याः पूर्वे खाम्पन्तामनुदृश्य धीरा अन्वाले भिरेरथियो नरश्मिन्न जज्जाग्रतो दूरमुदैति दैवं ततु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिभाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मरीकिणो जन्मे कृण्वन्ति विदते कुदीराः जलपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु दशमान्नलिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिवेदममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु दशमिन्द्रे च सामजयो गुम्भीरसमिन्द्रतिष्ठिता रथनाभाविवाराः दशम्योश्चित्तग्नो सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिर्श्वानिव जन्मनुयान्ये नीयते विशुभिर्वाजिन इव प्रतिष्ठन् जदजिर